अथ तृतीयः सर्गः। अथोवाच पुनर्वाक्यम् विराधः पूरयन् वनम्। पृच्छतो मम हि ब्रूतम् कौ युवाम् क्व गमिष्यथः। तमुवाच ततो रामो राक्षसम् ज्वलिताननम्। पृच्छन्तम् सुमहातेजा इक्ष्वाकुकुलमात्मनः। क्षत्रियौ वृत्तसम्पन्नौ विद्धिनौ वनगोचरौ। त्वाम् तु वेदितुमिच्छावः कस्त्वम् चरसि दण्डकान्। तमुवाच विराधस्तु रामम् सत्यपराक्रमम्। हन्त वक्ष्यामि ते राजन्निबोध मम राघव। पुत्रः किल जवस्याहम् माता मम शतह्रदा। विराध इति मामाहुः पृथिव्याम् सर्वराक्षसाः। तपसा चाभिसम्प्राप्ता ब्रह्मणो हि प्रसादजा। शस्त्रेणावध्यता लोके छेद्या भेद्यत्वमेव च। उत्सृज्य प्रमदामेनामनपेक्षौ यथागतम्। त्वरमाणौ पलायेथान्नवान् जीवितमाददे। तम् रामः प्रत्युवाचेदम् कोपसंरक्तलोचनः। राक्षसम् विकृताकारम् विराधम् पापचेतसम्। क्षुद्रधिक्त्वाम् तु हीनार्थम् मृत्युमन्वेषसे ध्रुवम्। रणे प्राप्स्यसि सन्तिष्ठ न मे जीवन् विमोक्ष्यसे। ततः सज्यम् धनुः कृत्वा रामः सुनिशिताञ्छरान्। सुशीघ्रमभिसन्धाय राक्षसम् निजघानः। धनुषाज्या गुणवता सप्तबाणान् मुमोचः। रुक्मपुङ्खान् महावेगान् सुपर्णानिलतुल्यगान्। ते शरीरम् विराधस्य भित्त्वा बर्हिणवाससः। निपेतुः शोणिता दिग्धा धरण्याम् पावकोपमाः। स विद्धोऽन्यस्य वैदेहीम् शूलमुद्यम्य राक्षसः। अभ्यद्रवत्सु सङ्क्रुद्धस्तदा रामम् स लक्ष्मणम्। स विनद्य महानादम् शूलम् शक्रध्वजोपमम्। प्रगृह्याशोभत तदा व्यात्तानन इवान्तकः। अथ तौ भ्रातरौ दीप्तम् शरवर्षम् ववर्षतुः। विराधे राक्षसे तस्मिन् कालान्तकयमोपमे। सप्रहस्य महारौद्रस्थित्वा जृम्भत राक्षसः। जृम्भमाणस्य ते बाणाः कायान्निष्पेतुराशुगाः। स्पर्शात्तु वरदानेन प्राणान् संरोध्य राक्षसः। विराधः शूलमुद्यम्य राघवावभ्यधावता। तच्छूलम् वज्रसङ्काशम् गगने ज्वलनोपमम्। द्वाभ्याम् शराभ्याम् चिच्छेद रामः शस्त्रभृताम्बरः। तद्रामविशिखैश्छिन्नम् शूलम् तस्यापतद्भुवि। पपाताशनिना छिन्नम् मेरोरिव शिलातलम्। तौ खड्गौ क्षिप्रमुद्यम्य कृष्णसर्पा विवोद्यतौ। तूर्णमापेततुस्तस्य तदा प्रहरताम् बलात्। सवध्यमानः सुभृशम् भुजाभ्याम् परिगृह्यतौ। अप्रकम्प्यौ नरव्याघ्रौ रौद्रः प्रस्थातुमैच्छत। तस्याभिप्रायमाज्ञाय रामो लक्ष्मणमब्रवीत्। वहत्वयमलम् तावत् पथानेन तु राक्षसः। यथा चेच्छति सौमित्रे तथा वहतु राक्षसः। अयमेव हि नः पन्था येन याति निशाचरः। स तु स्वबलवीर्येण समुत्क्षिप्य निशाचरः। बालाविव स्कन्धगतौ चकाराति बलोद्धतः। तावारोप्य ततः स्कन्धम् राघवौ रजनीचरः। विराधो विनदन् घोरम् जगामाभिमुखो वनम्। वनम् महामेघनिभम् प्रविष्टो द्रुमैर्महद्भिर्विविधैरुपेतम्। नानाविधैः पक्षिकुलैर्विचित्रम् शिवायुतम् व्यालमृगैर्विकीर्णम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे तृतीयः सर्गः।